ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जलशलाकया चक्षुर्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। अजस्रमभ्यासमुपेयुषा समम् अजस्रमभ्यासमुपेयुषासमम् मुपेयुषासमम् मुदैव देवः कविना बुधेन च मुदैव मुदैव देवः कविनां बुधेन च मुदैव देवः कविना बुधेन च दधौ पटीयान् समयम् नयन्नयम् दधौ पटीयान् समयन्नयन्नयम् दधौ पटीयान् समयन्नयम् नयम् दिनेश्वर श्रीहृदयम् दिने दिने दिनेश्वर श्रीहृदयं दिने दिने दिनेश्वर श्रीहृदयं दिने दिने अजस्रम् अभ्यासम् उपेयुषा समम् मुदा इ- मुदा एव एव मुदा एव देवः कविना बुधेन च दधौ पटीयान् समयं नयन्नयम् नयन् ओ नयन् नयम् नय अयम् नयन् अयम् ओ नयन् अयम् दिनेश्वरश्रीः उदयं अ, दिने दिने अ, आ, समयं दधौ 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 कः दधौ आ, दिनेश्वरश्री हा हा तत् दिनेश्वर द्वितीय श्रीः इति बहुवचनं विशेषणम् दिनेश्वर श्रीः इति विशेषणम् विशेषणम् अस्तु अस्तु अ, अयम् देवः समयम् अयम् देवः अयं देवः अस्तु अयं देवः अयम् अयं देवः देवः दधौ दधौ इत्युक्ते दधौ नाम धारयामास धृतवान् इत्यर्थः दृष्टवान् अस्तु अयं देवः दधौ कथं भूतः आम्, नयन् नयति किं नयति नयन् इति अस्ति परं तदपेक्षया दिनेश्वरश्रीः दिनेश्वरश्रीः अस्तु पटीयान् पटीयान् हम्म, दिनेश्वरश्रीः पटीयान् देवः हम्म। दधौ अयं देवः दधौ किं दधौ अयं कं देवः दधौ दधौ अथवा कं दधौ समयं न तत् समयं नयन् कथं इत्यत्र धारयति समयं नयन् इत्यत्र भवति समयं अतः नय अस्तु उदयं दधौ उदयं दधौ अस्तु दिवे दिवे दिने दिने उदयं दधौ किं कुर्वन् नयन् नयन् कं नयन् समयं नयन् हम्म, आ, कैः सह केन समम् बुधेन कविना बुधेन कविना बुधेन च कविना बुधेन च समम् कथं भूतेन कविना बुधेन च
उपेयुषा वा उपेयुषा उपेयुषा कविना बुधेन। कम उपेयुषा मु- मुदा कम कम एव कम कम अभ्यासं वा। हाँ आ, अभ्यासम उपेयुषा कथम अजस्रम अजस्रम अभ्यासम उपेयुषा कविना बुधेन च समम समयम नयन कथम समयम नयन मुदैव समयम नयन मुदा एव हम्म, हम्म, समयम समयं नयन्। नयन तर्हि आहत्य कथं भवति दिनेश्वरश्रीः पटीयान् अयं देवः अजस्रम् अभ्यासम् उपेयुषा कविना बुधेन च मुदैव समयन्नयन् दिने दिने उदयं दधौ अजस्रम् अभ्यासम् आह, उपेयुषा। दिनेश्वरश्रीः पटीयानयन् देवः हम्म, दिनेश्वरश्रीः आ, दिनेश्वरश्रीः नय न न पटीयान् अयन् देवः मटीया अयं देवः आ, किम् अजस्रम् अभ्यासम् उपेयुषा कविना बुधेन च हम्म, स, समम् मुदैव समयं नयन् मुदैव समयं नयन् अ, दिने दिने उदयं दधौ। అ. ఇక్కడ రెండు అర్థాలు ఇది శ్లేషాలంటారు ఆ, కాబట్టి ఆ ఒకటేమో నరరాజు పరంగా ఇంకొకటేమో సూర్యుడి పరంగా చెప్పాలి हम्म आदौ सूर्यस्य यदि पश्यामः सूर्यः कः दिनेश्वरः इत्युच्यते दिनेश्वरश्रीः यः सूर्यः वस्तुगत्या सूर्यः नाम किन्तु अत्र दिनेश्वरशब्दस्य सूर्यः इति साक्षात् नैव स्वीक्रियते सूर्यः इत्यस्मिन् अर्थे दिने ईश्वरस्य श्रीः यस्य सः नाम दिने नाम प्रभाकाले ईश्वरस्य परमेश्वरस्य इव श्रीः नाम किं प्राबल्यं यस्य तर्हि दिनेश्वरश्रीः इत्यस्य शब्दस्य कः अर्थः प्रकृते इत्युक्तौ सूर्यः इत्यर्थः दिनेश्वरश्रीः सूर्यः सः च समर्थः पटीयान् सः पटीयान् समर्थः कः अयं देवः इति सूर्यः अयं देवः इत्यनेन कथम् अयम् इदं शब्दस्य प्रयोगः इदमः प्रत्यक्षगतम् इत्युच्यते सूर्यः प्रत्यक्षः खलु प्रत्यक्षतया दृश्यते इत्यतः अयं देवः सूर्यः अजस्रं नाम सर्वदा सततं अजस्रम् अभ्यासम् अभ्यासं नाम सान्निध्यम् इत्यर्थः अनेन अस्य सान्निध्ये सर्वदा बुधग्रहः कविः नाम शुक्रग्रहः ओ अतः अस्य अभ्यासं नाम सान्निध्यम् उपेयुषा प्राप्तवता नाम अस्य सन्निधौ सन्निधिं प्राप्तवता केन बुधेन नाम बुधग्रहेण कविना नाम शुक्रग्रहेण च शुक्र। समं सर्वदा तैः सह सर्वदा मुदैव आनन्देनैव न तु दुःखेन आनन्देनैव कालं समयं नयन् कालं नयन् नाम नयति नाम किं कालयापनं कुर्वन् दिने दिने प्रतिदिनम् उदयं नाम किम् उदयः उदयं दधौ धारयामास धृतवान् कः सूर्यः तर्हि सूर्यः प्रत्यहं शुक्रग्रहेण बुधग्रहेण च सह कालयापनं कुर्वन् प्रत्यहं उदयं गच्छति इति एकः अर्थः द्वितीयः कः नरराजस्य अन्वयः कर्तव्यः दिनेश्वरश्रीः नाम दिने अत्र दिनेश्वरशब्दस्य सूर्यः इत्यर्थः सूर्यस्य इव श्रीः नाम प्रभा प्रकाशः यस्य सः दुने नाम सूर्य इव प्रकाशशीलः
समर्थः पटीयान् अयं देवः नाम नलमहाराजः अजस्रं नाम सर्वदा अभ्यासं नाम सान्निध्यम् उपेयुषा प्राप्तवता सहचारी नाम प्राप्तवता नाम सर्वदा तेन सह कः कः भवति बुधः कविश्च भवति कविना नाम काव्यशास्त्रविदा पंडितेन इत्यर्थः कविना बुधेन च बुधः नाम अत्र धर्मशास्त्रादिदर्शी नाम धर्मशास्त्रादि विदुषा च नाम एकस्तु काव्यशास्त्रवित् अपरस्तु धर्मशास्त्रवित् तेन सह सवं मुदैव आनन्देनैव समयं नयन् नाम सर्वदा अस्य सान्निध्ये काव्यशास्त्रवित् एवं दर्शनशास्त्रवित् अथवा नाम एकस्तु भवति काव्यशास्त्रेण किं भवति मनोरञ्जनं भवति धर्मशास्त्रादिविदित्यनेन तस्य किं इदं पाठवं జ్ఞాయతే యత్ పాలన పాఠవం అంటే నీకు కావ్యశాస్త్రం తెలిసిన వాడు ఇటు పక్కన మిగతా శాస్త్రాలు తెలిసిన వాళ్ళు వీళ్ళు ఎందుకు పాలన పరంగా అడ్వైజ్ ఇవ్వడానికి ఇటు పక్కన వాళ్ళు ఏంటది మనోరంజనం లాంటిది తై సహ ముదైవ ఆనందేనైవ సమయం నయన్ కాలయాపనం కుర్వన్ దినే దినే ఉదయం నామ అభ్యున్నతిం దధౌ ప్రాప్తవాన్ ధారయామాస ధృతవాన్ ఓకే తరిహి రెండు రకాలుగానే ఇక్కడ అర్థం చెప్పుకోవచ్చు ఈ ఉదయం దధౌ అని ఎట్లా దాన్ని ఎట్లా నల్లుడికి అన్వయించుకోవాలి ఉదయ నామ అభ్యున్నతి వృద్ధి దినదిన ప్రవర్ధమాన ఇత్యర్థः అవగతం అవగతం दिनेश्वर श्रीः इत्येव एकमस्ति प्रायः द्वेधा भवति एकं तु यदि सूर्यपरतया उच्यते दिने ईश्वरस्य श्रीः यस्य सः दिने ईश्वरस्य श्रीः यस्य सः दिनेश्वरश्रीः अथवा दिनेश्वरः नाम दिनस्य ईश्वरः दिनेश्वरः सूर्यः दिनेश्वरस्य श्रीः इव श्रीः यस्य सः दिनेश्वरश्रीः दिनेश्वरस्य श्रीः इव श्रीः दिनेश्वरश्रीः అంటే దీనిలో యాక్చువల్లీ పెద్ద పెద్ద సమాసాలు లేవు కానీ చాలా అర్థ గాంభీర్యమును ఇది ఎక్కువ అవును అవును శ్లోకం దాదాపు ఈ శ్లోకాలన్నీ ఇట్లానే ఉన్నట్టున్నాయి కదా అందుకనే కదా ప్రతి ఒక్క శ్లోకం కూడా దానిలో ఏదో ఒక కొత్త టేక్ ఉంటుంది అంటే ఇంతవరకు చూసిన వాటి కంటే దీనిలో ప్రతి ఒక్క దానిలో ఏదో ఒక అందుకనే నైషధం విద్వదౌషధం ఊరికే అనరుగా పెద్దవాళ్ళు అజస్రమభ్యాసముపేయుషా సమం ముదైవ దేవః కవినా బుధేన చ దధౌ పటీయాన్ సమయం నయన్నయం దినేశ్వర శ్రీరుదయం దినే దినే